मूक पंचशती पादारविंद शतकम् श्लोक 1-10 महिन्न पंथानं मदन परिपंथि प्रणयिनि प्रभो निर्नेतुं ते भवति यतमानोऽपि कतमः तथापि श्रीकाचे विह्यति रसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति मां गलग्राही पौरन्दरपुरवनी पल्लवरुचा धृतपातं यानामरुणमहसामादिमगुरुः समिन्धे बन्दूकस्तबकसह युद्ध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याचरणकिरणानामरुणिमा मराळीनां यानाभ्यस्सनकलनामूनगुरवे दरिद्राणां त्राणौ व्यतिकरसुरोध्यानतरवे तमस्काण्ड प्रौढि प्रकटनतिस्कारपटवे जनोऽयं कामाक्ष्याचरणनिलया स्पृहयते वहन्ति सैन्दूरीं सरणिमवनं रामरपुरीं पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्यास्तनतटनी चोलारुणपटी विभान्ति कामाक्ष्यां पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मराराते शूडावियति गृहमेधीहिमकरः ययो सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम् ययो पीठायन्ते विभुदमुकुटीनां पटलिकां ययो सौधायन्ते स्वयमुदयभाजो भणितयः ययो दासायन्ते सरसिजभवाध्याशरणयोः तयोर्मे कामाक्ष्यादिनमनु वरीर्वतु हृदयम् नयन्ति सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहित्यं नखकिरणचन्द्रार्धकचितां कवीन्द्राणां ह्यत्कैरवविकसनोद्योगजननी स्फुरन्ति कामाक्ष्या चरणरुचिसन्ध्या विजयते वीरा वैर्माञ्जीरै किमपि कथयन्तीव मधुरम् पुरस्तादानं व्रे पुरविजयिने स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलकप्ररोगं कामाक्ष्याचरणयुगली सा विजयते सुपर्वस्त्री लोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यम्भोभि विसृमरमरन्ध्रै सरसिजैः विधत्ते कामाक्ष्या चरणयुगलं बन्धुपदवी रजः संसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दददपि सदा मन्दगतितागां विधत्ते कामाक्ष्या चरणयुगमाश्चर्यनगरी The divine sloka 1-10
from Padaravinda Shatakam of Mooka Panchashati by Mooka Kavi. Let us all get the blessings of Sri Kamakshi. Om Shri Matre Namaha. Shri Gurubhyo Namaha.